अस्तु, आरम्भं कुर्मः। अद्य शुक्लपक्षत्रयोदशी ज्येष्ठमासः अस्ति। अधुना वयं प्रथमं चित्रस्य वर्णनं कुरु किञ्चित् क्रीडामः। तदनन्तरं शब्दस्य उपयोगं कुरु कथामालिनी। तत्र पर्यायेन कथा वक्तव्यम्। एककथा एव पर्यायेन, दट् इस् रौण्ड् राबिन् फेशन् कथा वक्तव्यम्। अन्तिमे चन्दामामा कथा। अस्तु, चित्रस्य वर्णनं कुरु। एकं चित्रं चिनोतु, तस्य उपरि 3 वाक्यानि रचयतु। कः अथवा का प्रथमं गन्तुम् इच्छति? अहं करोमि वा? प्रथमचित्रः महाभारत पर्वणस्य युद्ध पर्वणे अस्ति। तत्र भीष्मपितामहः what's that thing called? Arrows. I forgot the name. Sharah, right? One second. शराणां शय्या. शराणां शय्या उपरि what do you say, lying down? Shayanam No, it's not shayan. He's not sleeping, no. But that tradition is also right. So sharanam shayya upari शयनं कर्तुं दृश्यते। श्री कृष्ण भगवान् तस्य उपरि हस्तं स्थापित्वा किमपि वक्तव्यम् इति दृश्यते। तर्हि पार्श्वे अर्जुनः शरस्य उपयोगं कृत्वा पृथिव्यां जलं प्राप्नुं प्रयत्नं कर्तुं दृश्यते। सम्यक् वा? अस्तु, अन्य कोऽपि? अहं तृतीयचित्रं शृणोमि। तृतीयम् इत्युक्ते अत्र ब्लैक् एण्ड् वैट् चित्रम् अस्ति किल? अस्तु, तत् वस्तुतः चित्रदुर्ग फोर्ट् अस्ति, परन्तु यत् भवान् चिन्तयति तथैव वदतु। एतत् प्राचीन दुर्गनगरम् इव दृश्यते। नगरस्य पृष्ठे पर्वताः सन्ति। नगरस्य निर्माणशैली भारतीयशैली इव दृश्यते। तावदेव वा? वर्षिता महोदय। कुटशैली देवस्थानं वा एतत्? आम्, केरलदेवस्थानं। वत्सुलम् अस्ति खलु, अतः सत्यं। मलेनाडु पश्चिमघट्टप्रदेशेषु देवस्थानानि, देवालयाः कुटजरीत्या निर्माणं कुर्वन्ति। भवन्ति will be ideal. भवन्ति। धन्यवादः भगिनि। दृश्यते। एतत् शैलिः कुटजरीत्या शैलिः तत् प्रदेशेषु वृष्टिसमयेषु जलगमनं
अथवा जलनिर्गमन निर्गमनार्थं सम्यक् भविष्यति। तत्र कुटजस्य उपरि जलं स्थातुं तत्र अवकाशः न भवति। तदर्थं जलः सुलभरीत्या अधः गच्छति, अधः भूतले गच्छति, अथवा कुत्र नीचस्थानः अस्ति तत्र गत्वा जलाशयं प्राप्यति। अहं सरटस्य उपरि वदामि। काञ्चीपुरनगरे देवालये स्वर्णसरट द्रष्टुं शक्यते। जनाः एवम् अनुसरन्ति, यदि सरटस्य गृहे यदि सरटः गृहे कोऽपि दृश्यति पश्यति चेत् तद् सगुणः एव शगुनः एव। गृहस्य वर्धनार्थमेव अस्ति इति। तावदेव। नमस्ते मालती महोदय। मालती महोदय, न श्रूयते महोदय। मालती महोदय, मम ध्वनिः श्रूयते वा? यत् अहं वदामि तत् श्रूयते वा? महीनन् महोदय। श्रूयते महोदय। अस्तु, मालती महोदय प्रायशः श्रोतुं न शक्नोति। अहम् अग्रे गच्छामि। दृश्यते खलु? दृश्यते। अस्तु, शब्दस्य उपयोगं कुरु। ब्रू धातुः अस्ति अद्य। पञ्चवाक्यानि रचयित्वा अन्यजनान् अवसरं समर्पयतु। अर्थात् यदि इच्छति चेत् पञ्चवाक्यानि सर्वाणि लट्लकारे एव स्वीकर्तुं शक्नोति, नो चेत् लिट्लकारस्य एकं, लट्लकारस्य एकम्, एवं कर्तुं चिनोतु। यथा इच्छति तथा चिनोतु। Brew is eyebrow, no? वचनम् उवाच, वक्ता, वक्ष्यति, अतः एव अत्र स्थापितवान्। Oh. सत्यं ब्रूयात्, प्रियं ब्रूयात्, like that. This is boo, huh? ब्रू, परन्तु लृट्लकारे वक्ता, वक्ष्यति इति परिवर्तनं भवति। लट्लकारे ब्रवीमि, ब्रूवः, ब्रूमः इति भवति। कः अथवा का प्रथमं गन्तुम् इच्छति? वयं सर्वं संस्कृतभाषायां ब्रुवन्ति। ब्रुवन्ति, अस्तु। तदनन्तरं अन्य कोऽपि? पञ्चवाक्यानि प्रयासं करोतु। अन्य भिन्नभिन्न। अस्तु। अहं
पंजाबी भाषायां न ब्रवीमि। अस्तु। लट्लकारे केवलं वा? यथा भवती इच्छति तथा। Actually, my first line was wrong. Bruvanti should be for te, not vayam. It should be brumah. Vayam. Yeah, yeah. Vayam sarve संस्कृत भाषायां ब्रूमः, ते सर्वे संस्कृत भाषायां ब्रुवन्ति। मम प्रतिवेशिनः मराठी भाषायां ब्रवीति। अस्तु, चत्वारः एव स्वीकुर्मः। अग्रे अन्य कोऽपि? अहं सत्यं सदा ब्रवीमि। अस्तु। सर्वे मृदुवचनं ब्रवीषि। लोट् लकार वा? Everyone speak general words. ओके। पुनः वदतु महोदय। I think it shouldn't be ब्रवीषि because that's singular, right? That's tvam bravishi. If you're saying tvam bravishi, tvam bravishi, then you can say bravishi. Yeah. If you want to say lot lakar, अत्र मया न स्थापितं, परन्तु भवान् दृष्ट्वा वक्तुं शक्नोति। लोट् लकारे कथम् अस्ति गुरु धातु? भारतदेशे सर्वे अनेका भाषाः ब्रुवन्ति। भाषया ब्रुवन्ति। ब्रुवन्ति। अस्तु। परश्वः प्रधानमन्त्री 9 वक्ष्यति। मया कर्तरि is direct, right? एतत् सर्वं परस्मैपदम्। अहम् एका कथां वक्ष्यामि। अस्तु। मम पितुः उवाच, त्वं सदा सन्मार्गे गच्छतु इति। साधु। वयं सर्वे संस्कृतभाषायां ब्रूमः। महेन्द्र महोदय। सा मित्राय कथा ब्रवीति। मित्राय ब्रवीति। अस्तु। मालती महोदय। शिक्षिका सर्वे छात्राः ब्रवन्ति मास्तु वा? No. You should not talk. What do you want to say? किं वक्तुम् इच्छति? The teacher tells the students don't talk. The student don't talk. That will be lot lakar. एकनिमिषम् अहं दृष्ट्वा वदामि वा कथं गच्छति इति? मा ब्रवन्ति। एकनिमिषम् वदामि। ब्रू न वक्तव्यम् इति शिक्षिका बालकान् सूचयन्ति।
लोट् लकार खलु लोट् लकार एवं गच्छति ब्रवीतु ब्रूतां ब्रुवन्तु ब्रूतात् ब्रूतं ब्रूत ब्रवाणि ब्रवाव ब्रवाम पुनः वदामि लोट् लकार कर्तरि ब्रवीतु अथवा ब्रूतात् अथवा ब्रूतात् ब्रवीतु ब्रूतात् अथवा ब्रूतात् ब्रूतां ब्रुवन्तु ब्रूतात् अथवा ब्रूहि तदनन्तरं ब्रूतं ब्रूत ब्रवाणि ब्रवाव ब्रवाम पुनः मालती महोदय किं वक्तुम् इच्छति द्वौ शिक्षकौ खलु किं वदन्ति किं वदन्तौ शिक्षकाः maybe you can make a general statement then you can अस्तु शिक्षकाः it will be ब्रुवन्तु बालके बालकानि न बालकौ बालकाः बालकान् बालकान् एवं वदन्ति एवं ब्रुवन्ति नो एवं ब्रुवन्ति but then the sentence you want to say ब्रुवन्तु खलु because of the load किं no should we use ब्रुवन्तु here I don't know don't talk would be मा वदन्तु न वदन्तु no किमपि न ब्रुवन्तु is it right to use ब्रुवन्तु there I don't know why not I don't see an issue don't converse okay मा ब्रुवन्तु मा ब्रुवन्तु अस्तु अग्रे गच्छामः वा लुट् लकार if I'm not wrong is future tense अतः द्वौ बालकौ अग्रिममासस्य वक्तारौ they are the speakers of next month अस्तु अग्रे गच्छामि कथामालिनी अधोलिखितशब्दानां प्रयोगं कृत्वा पर्यायेण कथां कथयामः चित्रस्य सहायेन कथा रचयतु परन्तु सर्वाणि वाक्यानि भवान् अथवा भवती एव वक्तव्यम् इति न यावत् पर्यन्तं कथायाः अवधानं कर्तुं शक्नोति तावत् पर्यन्तं करोतु तदनन्तरम् अन्य कोऽपि पुनः कथायाः अग्रे नयितुं शक्नोति अवगतं खलु आम् आं वदामि मम प्रतिवेशिनस्य गृहे एकः बृहत् वृक्षः अस्ति एकवाक्यमेव वा तस्य वृक्षस्य वृक्षे बहूनि फलानि अपि सन्ति बालकाः तत्र आरोहित्वा फलं पुष्पं च what's a plural आरोहणं कृत्वा अवचिनन्ति अवचिनोति अवचिनोति no I'm saying balakaha plural बालकाः चिनोति चिन्वन्ति अहं वदामि चिनोति चिन्वन्ति I guess चिनुवन्ति आम् चिनोति चिनुतः चिन्वन्ति चिनोषि चिनुतः चिनुथ चिनोमि चिन्वः चिन्मः so चिनुवन्ति चिन्वन्ति अवचिन्वन्ति अस्तु अत्र तावदेव अग्रे कः कथायाः अग्रिम ते बालकाः मम गृहस्य
पार्श्वे पुष्पशाखा शाखान् अपि अवचिन्वन्ति। अहं किञ्चित् कानिचन समये शापः दातुम् इच्छामि, परन्तु संयमं कृत्वा स्वयं वदामि, न ते बालकाः एव एतानि कार्याणि कर्तुं शक्यते, क्षमां कुर्मः इति। What is the Uttama Purusha Ekavachana for kurmah? I'm sorry, I forgot. एकवचन न करोमि करोमि iti. Okay. Karomi only, right? Karomi, yes. Karomi kurmah. क्षमां करोमि इति उक्त्वा समाधानं भवामि। अस्तु, तदनन्तरं महेन्द्र महोदय। मालती महोदय। अस्तु, अहं वदामि। बालकाः जानन्ति अस्मिन् वाटिकायाम् एकः कूपः अस्ति। कूपः सर्वदा पिहितम् अस्ति। किमर्थं पिहितम् इत्युक्ते एका कथा अस्ति। यदि पिधानं निष्कासयति चेत् तस्मात् प्रेताः बहिः आगच्छन्ति इति। मम गृहस्य समीपे एकः तिन्त्रिणी वृक्षः अस्ति। वृक्षायां प्रेताः अस्ति। श्रापः अपि अस्ति। कीदृशश्रापः महोदय? That's what I'm trying. Those who plug the tambourines will fall sick. Oh, okay. Something like if you don't take permission and pluck, you will fall sick. अस्तु, यः अधिकारेण विना वृक्षस्य फलानि अवचिनोति, सः श्रापस्य कारणेन किं भवति? They fall sick. What is that? ज्वरं प्राप्नोति। महेन्द्रन् महोदय। अनारोग्यं प्राप्नुवन्ति। अनारोग्यं प्राप्नुवन्ति। Basically, now all the words are over, right? We have to create. No, you try to connect any story. Actually, the idea was that you continue the story. It's okay. Try. प्रयासं करोतु। तर्हि पर्मिशन् इत्युक्ते अनुमतिं। अनुमतेन विना। वदतु महोदय। उपविष्टः अस्ति, तिष्ठति अस्ति, शृणोति अस्ति, चीत्कारः अस्ति, चिन्तयति अस्ति। लघुबालकाः सदा तत् परीक्षितुम् इच्छन्ति। किं परीक्षितुं यदि शापः अस्ति वा न वा इति परीक्षितुम् इच्छन्ति। अस्तु
अग्रे ततः एकः बालकः वृक्षाम् आरोहितः सः आरोहणं करोति सः कतिचित् फलानि अच्छिनति अस्तु अहम् अग्रे कथा वदामि तस्य बालकस्य नाम अस्ति महीधर गृहं गत्वा अग्रिमदिने विद्यालयं न आगच्छति अतः तस्य मित्राणि बहु चिन्तितः सन्ति ते चिन्तयन्ति ओहो शापस्य कारणेन एव सः न आगतवान् इति कोऽपि अग्रे कथा नेतुम् इच्छति वा When they plucked, there was a loud noise. Chitkarah asti. What? ओ अस्तु ते पुनः वृक्षं प्रति गत्वा अन्य फलं अवचिनोति तदा एकः चीत्कारः श्रूयते श्रुत्वा ते सर्वे बिभीतवन्तः तर्हि कर्णौ पिहित्वा तत् वृक्षस्य वृक्षः अवरोहति अवरुवन्ति बिकास् देयर आर मेनी अवरुवन्ति बालकः अवरुवन्ति तदनन्तरं पलायनं कुर्वन्ति ते श्रीधरस्य गृहं तदनन्तरं गच्छन्ति तत्र श्रीधरस्य माता आगत्य वदति किं वदति अहं वदामि वा महीधर फलं हस्तप्रक्षालनेन विना खादितवान् अतः स्टमक् पेन् किं वेदना उदरवेदना कारणेन सः विद्यालयं न गतवान् What about these two musicians who are there on top? They are the ones telling the story. चीत्कारस्य रहस्यं किं मालति महोदय एतौ यत् भवती उक्तवती तयोः कारणेन वा Told something, I forgot. अस्तु अतः श्रीधरस्य मित्राणि चिन्तितवन्तः ते भीताः आसन् ते अपि भीताः आसन् वा बालकाः भीताः आसन् अतः We got these two musicians to make music so that the fright goes away.
चीत्कारस्य रहस्यं किम्? ऐ थिङ्क् यु हव् टु क्लोस् दट्. प्रेताः. प्रेतः एव वा? अस्तु स्थापयामः वा? प्रेताः पिहितम् अस्ति, पिहितम्. प्रेताः वृक्षस्य उपरि अस्ति वा? प्रेताः वृक्ष अदृश्यमस्ति. अधः अस्ति. अधः अधः. अदृश्यमस्ति. कूपे अपि अस्ति. हा, कूपी अपि अस्ति. कूपः अपि केवलं अस्ति. श्रोतुं शक्यते, किमपि कर्तुं न शक्नोति. दर्शनं न भवति. प्रेतः किमपि कर्तुं न शक्नोति, केवलं चीत्कारः एव करोति. अत्रैव स्थापयामः वा? नो चेत् अन्य किमपि वक्तुम् इच्छति वा कोऽपि? अत्र फलस् अस्ति किल? फलश्रुतिः आवश्यकं वा? There is a big building there. What's happening there? अग्रिम शनिवासरे वयं तत्र गच्छामः. ते भूत बंगला अस्ति, भूत बंगला. भूत बंगला आसीत्, परन्तु सर्वे वाटिकायामेव कथा रचितवन्तः, अतः अहमपि तदेव. No, there are different ghosts inside. प्रासादस्य बहिः प्रेताः सन्ति. प्रासादस्य अन्ते बहु दुष्टः मनुष्याः सन्ति. दुष्टमनुष्याः सन्ति. प्रेतः तान् दृष्ट्वा भीतः भवति. भविष्यकाले मनुष्याः एव प्रेताः भवन्ति खलु, भविष्यन्ति. अस्तु, अग्रिम चन्दामामा कथा. अहं पुनः पुटं स्थापयामि, एकमेकं कृत्वा कथा पठामः. सम्यक् खलु? असत्यपरम्परा एव किल? दृश्यते खलु? Are you putting the link on the WhatsApp group? न, मया अधुना प्रेषितमस्ति. सर्वे द्रष्टुं शक्नुवन्ति खलु? आमाम्. स्क्रीन् मध्ये स्क्रीन् मध्ये एव. अन्य कोऽपि न आगच्छति इति अहं चिन्तयामि. अस्तु, कः प्रथमं अहं पठामि. असत्यपरम्परा. माधवपुरस्य भूस्वामिनः गृहे गोविन्दः सेवकः आसीत्. गोविन्दस्य पिता अपि तस्मिन्नेव गृहे सेवकः आसीत्. गोविन्दस्य बाल्ये पिता मृतः. मातरं विना समीपबन्धुः तस्य कोऽपि नास्ति. अतः दयालुः भूस्वामी एव गोविन्दं पोषितवान्. तथैव पितुः स्थाने एव गोविन्दं नियोजितवान्. गोविन्दः युवकः अभवत्. भूस्वामी गोविन्दं पुत्रम् इव वात्सल्येन पोषयति स्म. एकदा भूस्वामी गोविन्दम् एकं कार्यम् उक्तवान्. आगामि पूर्णिमायां पार्श्वग्रामस्य भूस्वामिनः पुत्रेण सह मम पुत्र्याः विवाहस्य निश्चयकार्यक्रमः चिन्तितः आसीत्. कारणान्तरेण सः कार्यक्रमः अग्रे नीतः. एतं विषयं पार्श्वग्रामस्य भूस्वामिनं सूचयतु इति उक्त्वा भूस्वामी नगरं गतः. एकवारम् अनुवादम् आवश्यकं वा? नो चेत् अग्रे अन्य कोऽपि पठतु. अनुवादम् आवश्यकम्? आवश्यकं. वर्षिता महोदय, एकवारं सुलभभाषायाम् अन्वयम्. माधवपुरम् इति एकपुरं. तत्र भूस्वामी इत्युक्ते लैंडलॉर्ड एकः आसीत्. तत्र गोविन्दः सर्वेंट आसीत्, सेवकः आसीत्. किमर्थम् इत्युक्ते गोविन्दस्य पिता अपि तस्मिन् एव गृहे सेवकः आसीत् पूर्वं. गोविन्दः कदा बालकः आसीत् तदापि तस्य पितः मृतः. इदानीं गोविन्दस्य माता एका एव तत्
पुरे तस्य समीपम् आसीत् परन्तु तत् क्षम्यतां सः भूस्वामी लैंडलॉर्ड तं गोविन्दं स्वपुत्र इव पोषितवान् इत्युक्ते he raised him as his son itself. गोविन्दः इदानीं युवकः एकदा भूस्वामी गोविन्दम् एकं कार्यम् उक्तवान्. He says or he tells a work to do, task to be done. आगामी पूर्णिमायां in the next full moon day पार्श्वग्रामस्य भूस्वामिनः पुत्रेण सह with the son of next or nearby city or nearby place landlord's son. My daughter's wedding has been fixed. विवाहस्य निश्चयकार्यक्रमः चिन्तितः आसीत्. We can say it is a engagement, निश्चयकार्यक्रमः. कारणान्तरेण because of some reasons सः कार्यक्रमः अग्रे नीतः. That program has been pushed or it has been postponed. एतं विषयं convey this thing, that is the engagement ceremony has been forwarded or postponed. Convey this particular message to that landlord. This is the task given by Govinda's landlord to Govinda. Yes. धन्यवाद. And he goes to the city. That landlord. Maindan Mode, पठतु. तत्पूर्वं वर्षिता भगिनी भवत्याः ध्वनि उच्चारणं च बहु सुन्दरम् अस्ति. धन्यवादः भगिनी. सा संस्कृत संस्थायाम् एव कार्यमपि करोति महोदय. I think कर्णाटक संस्कृत यूनिवर्सिटी खलु? न नास्ति नास्ति मैत्री संस्कृतप्रतिष्ठानं. मैत्री गुरुकुलं वा? न मैत्री गुरुकुलं नास्ति, मैत्री संस्कृतप्रतिष्ठानम् इति एकं प्रतिष्ठानम् अस्ति. कुत्र अस्ति? बसवेश्वर नगरे अस्ति. तस्य विषये लिंक प्रेषयन्तु कृपया. ग्रुप् लिंक वाट्सएप ग्रुप् मध्ये प्रेषयतु. अस्तु अस्तु प्रेषयामि. पठतु महोदय. मैन्दन् महोदय. गोविन्दः यथा प्रस्थातुम् उद्युक्तः तथा कार्यभारे किमपि अन्यत् कार्यम् आदिष्टवान्. ततः स्वामिनी यजमानस्य पुत्री च अन्यत् कार्यम् उक्तवत्यौ. सूर्यास्तपर्यन्तम् अपि एतादृशकार्याणि एव आपतितानि. पार्श्वग्रामस्य मार्गः बहु निम्नोन्नतः वक्रः च आसीत्. रात्रौ पूर्वं ग्रामतः प्रत्यागमनं बहु कष्टं, किन्तु यजमानस्य कार्यं तत् अवश्यं करणीयम् एव. अतः गोविन्दः किं करणीयम् इति चिन्तयन् आसीत्. अवगतं वा? I think just as Govinda was about to leave, the Bhuswami told him another work. After that, the house lady, who is a landlord daughter, also gave him some works. That until the sunset, he was busy with all these tasks. The road to the nearby village is not even and like bending and going, not straight road. Nimna unnata. So unnata is high and low. Not high, low. High end. Vakra is like not straight.
So it is like returning to the village before the nightfall is very difficult. But it boosts landlord's worth. So without failing, he has to do. So Govinda was thinking, Kim Karaniyam, what should I do? Like that. अस्तु पठामि वा अग्रे? तदा वृद्धः सेवकः उक्तवान्, the old man said to the servant, गमनकाले एव रात्रिः भविष्यति. On the way back it will be night. रात्रौ सर्पादि जन्तवः सञ्चरन्ति. In the night snakes and other critters will be crawling around. अतः इदानीं न गच्छतु. That's why don't go right now. कार्यक्रमार्थम् इतोपि चतुर्णां दिनानाम् अवकाशः अस्ति. For the program there is still 4 days left. श्वः अनारोग्यव्याजेन विरामः स्वीकृत्य ग्रामं गत्वा आगच्छतु. Tomorrow, with the excuse of bad health, take a leave and then go to the village. अद्य रात्रौ एव यजमानः पृच्छति चेत् गत्वा आगतवान् इति वदतु. Today night only you ask the owner if चेत् गत्वा आगतवान्. What's that? अद्य रात्रौ एव यजमानः पृच्छति चेत् Ask him to lie, is it? The owner will ask. Huh? अद्य रात्रौ एव यजमानः पृच्छति. If you ask tonight itself, गत्वा आगतवान् इति सः वदति. I think there's a mistake there. So he will say, go now itself. No, he's asking him to tell him. So vadatu only. Yeah. What the meaning of it is? If So you should say that he has already gone and returned. You should Correct. lie. yeah, if the owner asks, यजमानः पृच्छति चेत्, if the owner asks tonight only, then tell him that I've already gone and come. गत्वा आगतवान् इति वदतु. I've already gone and come. गोविन्दः अपि एतम् उपायम् अङ्गीकृतवान्. Govinda also used the same excuse. रात्रौ यजमानः आगत्य पृष्टवान् गोविन्द. Night only the owner came and had asked Govind, पार्श्वग्रामं गत्वा आगतवान् वा? Have you gone to the neighboring village and come back? आं पठामि. आं गत्वा आगतवान् इति उक्तवान् गोविन्दः. यजमानः पुनः पृष्टवान्, वार्तां यजमानसमीपे उक्तवान् वा अथवा अन्यस्य कस्यचित् समीपे? भूस्वामी एव गृहे आसीत्, तस्य समीपे एव उक्तवान् इति तस्य उत्तरम्. एतां वार्ता श्रुत्वा भूस्वामी किम् उक्तवान्? भूस्वामी asked double quote, किम् उक्तवान्? Again reply, विशेषं किमपि न उक्तवान्, तथैव अस्तु इति अङ्गीकृतवान्. भूस्वामी पुनः पृष्टवान्, गोविन्द, मार्गे नद्यां प्रवाहः आसीत् इति श्रुतवान् अहम्. There was river overflowing iti I heard. भवान् कथं गतवान्? गोविन्दः शीघ्रमेव उक्तवान्, श्रीमन्, अहं बाहुतरणं जानामि किल. गमनसमये बाहुतरणं कृतवान्, आगमनसमये नौकया आगतवान्. So he was swimming at the end. अवगतं खलु? अनुवादं न Except that Bahutaranam is swimming, I think, no? Bahutaranam, I think, is diving, maybe. No, Bahu is Bahu. Okay, yeah. Bahutaranam. Bhuswami Govindasya uttaram shrutva shirah itastatah chalayati sma. So he started shaking his head. Govindah chintitavan mama uttaratah यजमानस्य संशय न
utpanna eva iti. So he thought that the Yajman believed him. So there's no doubt. He didn't have any doubt. Yajmanah punah prishtavan भूस्वामिन् पुत्रेण यः तस्य मातुलगृहतः स्वगृहम् आगन्तव्यम् आसीत्. So he asked him again, Bhuswami's son, is he coming here or what? No, he's coming here tomorrow. Tomorrow. Returned from the uncle's house. Yesterday. Tasya matulagrihatah, from his mother's place, swagriham agantavyam asit. He was supposed to return yesterday. Bhuswami's son. Saha agatvan va. Did he come? Am Shriman putrah grihe eva asit sah kada pratyagatavan iti aham na janami iti Govindah salilam uttavan. What is salilam? I don't know. Casually. Okay. With easily. Okay. So he casually told him that he was there in the house. Iti aham na janami iti. No, he told he didn't know. He doesn't know. No, he said yes, he was. I don't know when he came. Iti aham na janami. No. Saha kada pratyagatavan iti aham na janami iti Govinda salilam uktavan. So he was supposed to return. He asked him, did he return? He said yes, he's returned. But when he came back, I don't know. Astu tasya grihasya puratah ekah amravrukshaha asit. So this is a mango tree. Sah vriksha idanim pushpitah va. Did it flower? Seema Mother. Varshita. Oh, sorry, Kshamita. Varshita Mother. क्षम्यताम् अहं पठितुं आवश्यकं वा? यत् मया ब्लू नीलवर्णेन एकनिमिषं. गोविन्दः सधैर्यम् अस्तु. गोविन्दः सधैर्यम् उत्तराणि वदन् आसीत् किल. Govinda was telling the answers with all the confidence, right? Govindah idanim chintitavan. इदानीं वसन्तसमयः अतः बहुशः वृक्षः पुष्पितः एव स्यात्. So now Govinda was thinking, now it's a spring season, so all the trees will be with flowers. Or अतः बहुशः वृक्षः पुष्पितः एव स्यात् इति. Means probably all trees are filled with flowers or they are flowering. अतः गोविन्दः उक्तवान् इदमिदानीं किञ्चित् पुष्पितः. So he says now here and there it is flowering. एकस्य अनन्तरं अपरम् असत्यं वक्तव्यम् आपतितम् इति कृत्वा गोविन्दस्य मनसि एव भीतिः. So he thinks, oh, I'm telling a lie after a lie, so it will be a great fall for me. कार्यव्याजेन ततः निर्गन्तुं सः चिन्तितवान्. I didn't understand what is कार्यव्याजेन. Vyaja is like vaja, so in Hindi vaja, no? Karya vaja se. So by skipping the work. ततः निर्गन्तुं सः चिन्तितवान्. So it is better to leave from this place so that I will be saved. तदा भूस्वामी तं आहूय पृष्टवान्. So now the landlord calls him and again asks Govinda, तस्य गृहे कृष्ण गौः अस्वस्था आसीत् किल, सा इदानीं कथम् अस्ति. So now this landlord asked, in his house there was a black cow which was fallen ill. How it is now? If that Bhuswami has said Govinda the way you said it, he would have told everything. Govinda.
किं वक्तव्यम् इति गोविन्दः झटिति न ज्ञातवान्। भूस्वामी गोः चिकित्सां तु करोति एव। एवं चेत् गोः स्वस्था अपि स्यात् एव इति चिन्तयित्वा गोविन्दः उक्तवान्, कृष्णा गोः वा, सा इदानीं स्वस्था एव। भूस्वामी गोविन्दस्य परीक्षां कर्तुम् इच्छति स्म। अतः सः मन्दं हसन् पृष्टवान्, गोविन्द, तत्र भोजनं कृतवान् किल? भोजनं न कृतवान् इति वदामि चेत् भूस्वामिनः अपमानं कृतमिव भवति इति चिन्तयित्वा गोविन्दः उक्तवान्, बहु समीचीनं भोजनं प्रवेशितवन्तः, श्रीमन् इति। Pariveshitavanta is like, I think, serve the food. So Govinda did not immediately know what to say. He thought the landlord surely take care of the cow treatment. If so, the cow must be healthy now. So Govinda said, the black cow, she is now completely fine. The landlord wanted to test Govinda. So he smiled slightly and asked, Govinda, you had your meal there, didn't you? If he said, I did not eat, it would seem like insulting the landlord. Thinking this, Govinda said, sir, they served a very good meal. Malti Mother? Seema's not there? No, she dropped. यदे असत्यम् उक्त्वा पदे पदे असत्यम् उक्त्वा व्याकुलः गोविन्दः यजमानं पृष्टवान्, अहं गच्छामि वा? So every he started telling so many lies. Then Govinda asked, should I go? Tikshana drishtya Govindasya mukham pashyan Bhuswami uktavan, are Govinda, kada arambhya eva evam asatya vaktum abhyastavan iti. So with anger he looked at him and he said, from when you started learning, when you learned to tell lies, asatyam sarvam api yajamanaha nyatvan eva iti Govindaha alochitavan. So then Govinda understood that the landlord knew everything. Atah saha idanim bhitya kampate sma. So he started shivering. भूस्वामी मन्दं हसन् शान्तस्वरेण उक्तवान्, केनापि कारणेन गन्तुं न शक्तं चेत् तथैव वक्तव्यमासीत्। भवन्तं श्वः प्रेषयामि स्म। सत्यं वक्तुं भीतः भवान् असत्यम् उक्तवान्। एकस्य असत्यस्य गोपनार्थम् असत्यपरम्परायाः सृष्टिः कृतवान्। You created a world of lies. Asatya paramparayaah srishtihi kritavan. Idanim vastu sthitim gyatavan kila iti. Govindaha lajjaya kampamanaha shiraha namayitva tushnim sthitavan. So Bhuswami laughed slightly and in a calm voice he said, due to any reason, if you were not able to go, you should have said, Bhavantam shvaha preshayami sma. Then I will send you tomorrow. Satyam vaktum bhitaha bhavan asatyam vaktavan. You were afraid of saying the truth and you said lies. And from that lie, you created a parampara of world of lies. Idani vastu sthitim. I think the actual reality.
I'm assuming वस्तुस्थितिं ज्ञातवान् किल? Yeah. Vastu sthiti is the current situation. Reality. Reality. So he's Govinda very shy and scared and shivering and shaking. Shira namayitva, so he bows his head down. Tushnim sthitavan, he was quiet. Varshita Mohoday. अद्य सायङ्काले नगरे सः भूस्वामी मिलितवान्. Today evening I met that landlord at the town. अहं मुहूर्तपरिवर्तनविषये तं निवेदितवान्. I have conveyed about the engagement postpone time. किन्तु भवान् सः गृहे एव आसीत् इति असत्यम् उक्तवान्. But you said that you went to his house. तदानीम् एव भवान् असत्यं वदति इति अहं ज्ञातवान्. Then only I understood that you are telling lies. नद्यां प्रवाहः अस्ति इत्यपि असत्यम् उक्तवान् भवान्. You said that there is a overflow in the river again. वस्तुतः सा नदी शुष्का अस्ति इति भवान् न जानाति एव किल इति पृष्टवान् यजमानः. So you are not aware that river is actually in drought situation, or you can say it is very shallow right now and you don't know about it, isn't it? He asked. Nahi Shriman, बहुकालतः तस्यां okay. Mahendra Mohoday. न हि श्रीमान् बहुकालतः तस्यां दिशि अहं न गतवान् इति दिनस्वरेण उक्तवान् गोविन्द. यजमानः उच्चैः हसन् उक्तवान् तस्य पुत्रः इदानीम् अपि गृहं न प्रत्यागतवान्. तस्य गृहस्य पुरतः आम्रवृक्षः अपि नास्ति. केवलम् एकः निम्बवृक्षः अस्ति. एवमेव कृष्णवर्णायाः गोः विषयः अपि कल्पितः एव. तस्य गृहे कीदृशी गोः अस्ति इति अहमपि न जानामि इति. गोविन्दः अवनतं शिरः न अन्वितवान् एव. Avanatam The Shira. landlord said, Avanatam Shira. The landlord said, "No, sir, I have not gone in that direction for a long time." Govinda replied in a humble voice. The landlord laughed loudly and said, "The son has still not returned home. There is no mango tree in front of his house. There is only a neem tree. Even the story about the black cow was also imaginary. Myself, even I don't know what kind of cow exists in his house." Govinda kept his head bowed and did not raise it at all. Nimba is lemon, I think. Neem. Nimba is lemon, no? No? Neem? Lemon, I don't know, but this is definitely neem tree. Okay. Yajamana, Jambaka or something, no? Lemon is something else. Yeah, as per dictionary is Jambiram or something. Jambiram. Nimbukam api saktum shakyate. Parantu Nimba, it means neem itself, because in Yugadi prayer we say no Nimbadalam bhakshanam. Okay. Nimbadala bhakshanam. यजमानः आसन्दतः उत्तिष्ठन् उक्तवान्, "अस्तु, इतः परम् असत्यं न वदतु. उक्तम् असत्यं कदाचित् प्रकाशितं भविष्यति एव इति न विस्मरतु." Yajaman got up from the chair and he said that
don't lie. Param asatyam means big. Don't lie. Param means what? Big. Huh? Now, Don't lie. न वदतु तम असत्यम कदाचित प्रकाशितम भविष्यति इति न विस्मरतु. Don't your lies will get caught. You will get caught with your lies, will or be you will exposed. light kadachit prakashitam. It will It will become come to light. One day will expose. Someday it will come out. क्षामयन्तु भवन्तः क्षम्यन्तु भवतः अत्रत्य कार्याणां समापेन एव विलम्बः सञ्जातः. So doing other work, I got busy and it became late. Satyam vadami chet bhavantah kupitaha bhavanti iti chintayitva aham asatyam uktavan. So if I tell you the truth, you'll get angry, I thought. So I told the lies. Ita param janmani tadapi asatyam na vadami iti govindah namaskritya uktavan. So he folded his hands and he told that he will never lie. ಲೆಮನ್ ಗಂಭೀರ ಅಥವಾ ಜಂಬೀರ ಅಥವಾ ನಿಂಬು. Jambiram. I think you say ನಿಂಬು. I got confused because nimbu seems nimbu. ईकार ಅಂತ अस्ति चेत् तदा जंबीर अथवा गंभीर. नो चेत् केवलं निम्ब इत्युक्ते नीति. अस्तु. नगरात् आनीतं मधुरं भक्ष्यं गोविन्दस्य हस्ते दत्त्वा वात्सल्यपूर्णेन स्वरेण यजमानः उक्तवान्, अस्तु एतत् स्वामिन्याः हस्ते ददातु, भवान् अपि किञ्चित् खादतु. अस्तु, अत्रैव स्थापयामः. अग्रिमशनिवासरे पुनर्मिलामः. शुभरात्रि. अस्तु, शुभरात्रि. पुनर्मिलामः. Nice to see you, Varshita, after a long time. But yes, after a long time. बहु कालानन्तरं सा आगतवती. बहु